तत्त्वे सदा लीनो रामकृष्ण समाज्ञया यो धर्मस्थापनरतो वीरेशं तं नमाम्यहम् वीरेशं तं नमाम्यहम्। नित्रयं नमस्कृत्य तदुक्ति परिभावि च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते तस्यापत्यम् तस्य अपत्यम् इति द्विपदं सूत्रं। तस्य इति षष्ठ्यन्तं पदं वर्तते। अपत्यम् इत्यर्थे उक्ताः सामान्यप्रत्ययाः वक्ष्यमाणाः विशिष्टप्रत्ययाश्च भविष्यन्ति भवन्ति। उपगोः अपत्यम्। उपगुः इति कश्चित् महर्षिः तस्य अपत्यम् इत्यर्थे उपगु ङस् इत्यस्मात् तस्यापत्यम् इति सूत्रेण अण्प्रत्यये कृतध्यसमासाश्च इति प्रातिपदिकसंज्ञायां सुपः लुकि उपगु अण् लकारस्य हलन्त्यम् इति सूत्रेण इत्संज्ञायां लोपे च उपगु अ इत्यवस्थायाम् आदिवृद्धौ औपगु अ ओर्गुणः इति गुणे उवर्णान्तस्य भस्य गुणः स्यात् तद्धिते इति औपगु इति उकारस्य गुणे ओकारे औपगो अ इति जाते एचो यवायावः इति अवादेशे औपगव अ औपगव इत्यस्मात् सुप्रत्यये ऋत्वे विसर्गे च औपगवः इति रूपं भवति। इदानीं ननु तत्र मूले आदिवृद्धिः अन्त्योपधावृद्धिः बाधते इति विषयं प्रतिपादयितुं कामः ननु इति व्याख्याने आरभते। तत्र इयं पङ्क्तिः किमर्थम् आगता इत्युक्ते उपगु अ इत्यवस्थायाम् अचोनिति इति सूत्रेण अजन्ताङ्गस्य वृद्धिः स्यात् निति प्रत्यये परे इति वृद्धिः प्राप्ता अन्त्यवर्णस्य वृद्धिः प्राप्ता। एवं तद्धिते श्वचामादेः इति सूत्रेण उपगु इत्यत्र उकारस्य आदिवृद्धिरपि प्राप्ता। तर्हि किं करणीयम्? अन्त्यवृद्धिः करणीया वा आदिवृद्धिः करणीया वा इति प्रश्ने अत्र समाधानमुच्यते आदिवृद्धिः अन्त्यवृद्धिं बाधते इति एकः विषयः। आदिवृद्धिः अन्त्यवृद्धिं बाधते इति। एवमेव
आदिवृद्धिः उपधावृद्धिं च बाधते इति द्वितीयः विषयः। उपधावृद्धिः इत्युक्ते अत उपधायाः अतः वृद्धिः स्यात् ञिति णिति प्रत्ययपरे इति अत उपधायाः इति सूत्रेण उपधावृद्धिः अपि यत्र प्राप्यते, नाम आदिवृद्धिरपि प्राप्यते उपधावृद्धिरपि प्राप्यते, तादृशस्थलेपि आदिवृद्धिः उपधावृद्धिं बाधते इति। अतः अन्ततो गत्वा आदिवृद्धिः अन्त्योपधावृद्धिः बाधते, नाम अन्त्यवृद्धिम् उपधावृद्धिं च बाधित्वा आदिवृद्धिरेव आगच्छति इति तात्पर्यं तस्याः पङ्क्तेः। इदानीं कुत्र कीदृशस्थलेषु आदिवृद्धिरपि प्राप्यते उपधावृद्धिरपि प्राप्यते अन्त्यवृद्धिरपि प्राप्यते इति इदानीं व्याख्याने तत्र उच्यते। ननु उपगु अ इति स्थिते ओर्गुणात् परत्वात् अचोञ्नीति इति वृद्धिः स्यात्। इदानीं उपगु अ इत्यवस्थायां ओर्गुणः इति सूत्रेण गुणः प्रवृत्तः, एवमेव अचोञ्नीति इति सूत्रेण वृद्धिरपि प्राप्ता। तर्हि एकस्मिन्नेव स्थले सूत्रद्वयप्रवृत्तौ किं करणीयम् इति चेत् विप्रतिषेधे परं कार्यम् इति अस्ति। अतः ओर्गुणः इति गुणापेक्षया परत्वात् अचोञ्नीति इति सूत्रेण वृद्धिः प्राप्ता। यतोहि ओर्गुणस्य इत्यस्य अन्यत्र अवकाशः अस्ति, यत्र अचोञ्नीति इति सूत्रेण वृद्धिः न प्रवर्तते, तादृशस्थले ओर्गुणः इत्यस्य प्रवृत्तिरस्ति। यथा पशव्यं वायव्यम् इत्यादिषु पशु यत् तत्र वर्णान्तस्य भस्य गुणस्य तद्धिते यत् इति तद्धितप्रत्ययः। पशु इति उकारः अस्ति, तस्य गुणे पशो अवादेशे पशौ य पशव्य, एवमेव वायव्य वायु यत् वायो यत् वायौ यत् वायव्य वायव्यम् एवं रूपेण तत्र ओर्गुणः इत्यस्यैव अवसरः, तत्र अचोञ्नीति इत्यस्य अवसरः नास्ति। परन्तु औपगवः इत्यादिषु एकस्मिन्नेव स्थले सूत्रद्वयप्रसक्तौ विप्रतिषेधे परं कार्यम् इति सूत्रेण परं कार्यम् अचोञ्नीति इति वृद्धिः स्यात्। वृद्धिः भवति चेत् औपगवः इति रूपं तु न भवति इति विचारः उच्यते। ननु उपगु अ इति स्थिते ओर्गुणात्, नाम ओर्गुणः इति गुणापेक्षया परत्वात् परावर्तते अचोञ्नीति इति वृद्धिः। अतः परत्वात् अचोञ्नीति इति वृद्धिरेव स्यात्। तर्हि यत्र यत्र अचोञ्नीति इति प्रवर्तते तत्र ओर्गुणः इत्यस्य अवसरः एव न स्यात् खलु इति चेत् तथा नास्ति। ओर्गुणः इत्यस्य अन्यत्र अवसरः अस्ति यत्र अचोञ्नीति इति न प्रवर्तते। उदाहरणार्थं पशव्यः, तत्र ओर्गुणस्य पशव्यः इत्यादौ चरितार्थत्वात् ओर्गुणः इत्यस्य पशव्य इत्यादौ प्रवृत्तिरस्ति, तत्र अचोञ्नीति इत्यस्य प्रवृत्तिः नास्ति। अतः ओर्गुणः इति व्यर्थं तु नास्ति। सर्वत्र अचोञ्नीति इति यदि प्रवर्तेत तर्हि ओर्गुणः इत्यस्य अवसरः एव न स्यात् खलु इति वक्तुं न शक्यते। यतोहि ओर्गुणस्य इति सूत्रस्य अन्यदपि स्थलमस्ति यत्र अचोञ्नीति इति न प्रवर्तते। अतः ओर्गुणस्य पशव्य इत्यादौ चरितार्थत्वात्
उपगु इत्यत्र उभयोः प्रवृत्तौ परत्वात् अन्त्यवृद्धिः नाम अचोनिति इति वृद्धिरेव स्यात् तर्हि इष्टं रूपं न भवति इति एकः आशयः। अस्तु, इदानीं गुणः कृतः नाम कृते च गुणे इदानीम् अस्तु, तर्हि वृद्धिः भवति चेत् इष्टं न भवति चेत् गुणं कुर्मः। गुणं कुर्मश्चेत् किं भवति? उपगौ उपगो अ उपगौ अ इति भवति। उपगौ अ इति चेत् पुनः अत उपधायाः इति सूत्रेणापि वृद्धिः प्राप्यते। उपधायाः अतः वृद्धिः स्यात् नीति नीति तद्धिते परे। तर्हि अत उपधायाः इति सूत्रेण वृद्धिः स्यात् खलु। यदि गुणः क्रियते वृद्धिः स्यात्, यदि अन्त्यवृद्धिः क्रियते अनिष्टं रूपं स्यात्। नाम उभयथापि अन्त्यवृद्धिर्वा भवतु उपधावृद्धिर्वा भवतु औपगव इति रूपं तु न भवति इति तत्र आशयः। कृते च गुणे अवादेशे उपगु अ इत्यत्र गुणे कृते उपगो अ एचो एवायाः अवादेशे उपगौ अ। इदानीम् अत उपधायाः इति वृद्धिः दुर्निवारा नाम दुःखेन निवारयितुं योग्या तत्र वृद्धिः नाम अवश्यं प्रवर्तते तात्पर्यम्। इदानीं तत्र उदाहरणान्तरं दर्शयति। त्वष्टुः अपत्यं नाम इदानीम् औपगवः इति उदाहरणे अचोञ्नीति इति वृद्धिरपि प्रवर्तते, अत उपधायाः इति वृद्धिरपि प्रवर्तते। तर्हि किं कर्तव्यमिति प्रश्नः अस्ति। एवमेव अन्यत्र एकत्र अन्त्यवृद्धिः प्राप्यते, अपरत्र उपधावृद्धिः प्राप्यते, तादृशम् उदाहरणमपि ददाति। त्वष्टुः अपत्यं त्वाष्ट्रः, त्वष्टुः अपत्यं पुमान्, त्वाष्ट्रः इति भवति। तत्र त्वष्ट्र अण् तस्यापि किमिति अण् त्वष्ट्र अ इति अस्ति। आदिवृद्धौ त्वाष्ट्र अ इको एणचि अणादेशे त्वाष्ट्र ऋत्वे विसर्गे त्वाष्ट्रः इति प्रक्रिया भवति। इदानीं प्रश्नः कः इत्युक्ते त्वष्ट्र अ इत्यवस्थायाम् अचोनिति इति सूत्रेण अन्त्यवृद्धिः प्राप्ता। एवमेव तद्धिते श्वचामादेः इति आदिवृद्धिरपि प्राप्ता। किं करणीयम् इति प्रश्नः अस्ति। एवमेव मघवतः अपत्यं माघवतः इत्यादौ मघवत् अ इति अस्ति। अत्रापि आदिवृद्धिः प्राप्ता, अत उपधायाः इति सूत्रेण उपधावृद्धिरपि प्राप्ता। किं कर्तव्यम् इति अत्रापि प्रश्नः अस्ति। अत्र उभयत्रापि ओर्गुणः इति गुणः न प्रवर्तते। अत्र केवलम् आदिवृद्धिः प्रवर्तते, अन्त्यवृद्धिः प्रवर्तते त्वाष्ट्रः इत्यत्र। एवमेव माघवतः इत्यत्र आदिवृद्धिः प्राप्यते, उपधावृद्धिः प्राप्यते। किं करणीयमिति प्रश्नः अस्ति। अत्रापि उभयत्रापि त्वाष्ट्रः इत्यत्र माघवतः इत्यत्र उभयत्रापि ओर्गुणः इति न प्रवर्तते। अतः अत्र द्वयोः प्रसक्तिः अस्ति। ततः गुणाप्रसक्त्या तत्र ओर्गुणः इति गुणस्य अप्रसक्त्या अन्त्योपधावृद्ध्योः निर्बाधत्वाच्च अन्त्योपधावृद्धि अत्र अवश्यं प्राप्यते। तर्हि किं करणीयम्? विप्रतिषेधे परं कार्यमिति अस्ति खलु। न च परत्वात् आदिवृद्धौ अन्त्योपधावृद्धि बाध्येते इति न च वाच्यम् इति। एवं न वक्तव्यम् इति। परत्वात् आदिवृद्धिः क्रियताम्। त्वाष्ट्रः इत्यत्र आदिवृद्धिः अन्त्यवृद्धिः इति वृद्धिद्वयं प्राप्तम्। एवमेव माघवतः इत्यत्रापि
आदिवृद्धिः प्राप्ता उपधावृद्धिश्च प्राप्ता विप्रतिषेधे परं कार्यम् इत्यनेन परा तु आदिवृद्धिरेव भवति तर्हि इष्टसिद्धिर्भवति खलु इति चेत् एवं वक्तुं न शक्यते। नाम परत्वात् आदिवृद्धौ अन्त्योपधावृद्धि बाध्येते। नाम आदिवृद्धिः अन्त्यवृद्धिं पधावृद्धिं च बाधते परत्वात् इति वक्तुं न शक्यते। किमर्थम्? विप्रतिषेधे हि परस्य पूर्वबाधकता। विप्रतिषेधे परं कार्यमित्यत्र परस्य पूर्वबाधकत्वम् उच्यते। न चेह विप्रतिषेधोऽस्ति, अत्र विप्रतिषेधेव नास्ति। विप्रतिषेधो नाम कः? तुल्यबलविरोधे सति परं कार्यं स्यात्। तुल्यबलविरोधः नाम क्वचिल्लब्धावकाशयोः नाम अन्यत्र चरितार्थयोः द्वयोः शास्त्रयोः एकस्मिन् लक्ष्ये एकस्मिन् उदाहरणे प्रसक्तिः प्रवृत्तिरेव विप्रतिषेधः तुल्यबलविरोधः। अत्र तु आदिवृद्धेः स्थानं भिन्नम्, अन्त्यवृद्धेः वा उपधावृद्धेः वा स्थानं भिन्नमेव। अतः देशभेदेन उभयसम्भवात्। देशभेदेन आदिवृद्धिरपि कर्तुं शक्यते, अन्त्यवृद्धिरपि कर्तुं शक्यते, अथवा उपधावृद्धिरपि कर्तुं शक्यते। यतोहि प्रदेशभेदः अस्ति। विप्रतिषेधे परं कार्यमिति कदा प्रवर्तते? यथा पूर्वमुक्तं खलु, तत्र ओर्गुणः उपगुआ इत्यवस्थायाम् ओर्गुणः इति गुणः अपि प्रवृत्तः, अचोजनिति इति वृद्धिरपि प्रवृत्ता। यतोहि एकस्यैव उकारस्य स्थाने ओर्गुणः इति गुणः अपि प्रवृत्तः, अचोजनिति इति वृद्धिरपि प्रवृत्ता। तादृशस्थले एव विप्रतिषेधे परं कार्यम् इति वक्तुं शक्यते। एकस्मिन्नेव लक्ष्ये उभयोः सूत्रयोः प्रवृत्तौ विप्रतिषेधे परं कार्यम् इति वक्तुं शक्यते। अत्र तु आदिवृद्धिः इत्यस्य प्रदेशः स्थानं लक्ष्यं भिन्नमेव, अन्त्यवृद्धेः अथवा उपधावृद्धेः स्थानं लक्ष्यम् उदाहरणं भिन्नमेव। अतः अनयोः विप्रतिषेधेव नास्ति। एकस्मिन् लक्ष्ये तत्र द्वयोः सूत्रयोः प्रवृत्तिरेव नास्ति। आदिवृद्धिः क्रियताम्, अन्त्यवृद्धिरपि क्रियताम्, कोऽपि क्लेशः नास्ति। यतोहि अन्त्यवृद्धेः स्थानं भिन्नम्, आदिवृद्धेः स्थानं भिन्नम्। अतः अत्र देशभेदेन स्थानभेदेन उभयवृद्धिरपि भवितुं शक्यते इत्याशयः। नापि अन्त्योपधावृद्ध्योः अपवादः आदिवृद्धिः इति वक्तुं शक्यम्। तर्हि अत्र आदिवृद्धिः अपवादः इति उच्यताम्। अन्त्यवृद्धेः आदिवृद्धेश्च अपवादो भवति आदिवृद्धिः इति उच्यताम् इति चेत् तदपि वक्तुं न शक्यते। यतः एकम् उदाहरणं दर्शयति। सुश्रुतः अपत्यं सौश्रुतः इत्यादौ अन्त्योपधावृद्ध्योः अप्राप्तयोरपि आदिवृद्धेः प्रवृत्तेः। नाम अन्त्यवृद्धिम् उपधावृद्धिं च बाधित्वा अपवादत्वात् आदिवृद्धिरेव भवति इति वक्तुं न शक्यते। यतोहि सुश्रुत इति शब्दः अस्ति। सुश्रुत, सुश्रुतः अपत्यम्, तत्र सुश्रुत इति उपधायाम् उकारः अस्ति, अतः अत्र अत उपधायाः इति न प्रवर्तते। एवम् अन्त्यः अच् नास्ति, अतः अचोजनिति इत्यपि न प्रवर्तते। तर्हि अत्र अन्त्यवृद्धिम् उपधावृद्धिं च बाधित्वा इत्युक्ते तयोः अपवादत्वेन आदिवृद्धिरेव भवतु इति वक्तुं न शक्यते। यतोहि आदिवृद्धेः यत्र प्रवृत्तिरस्ति, अन्त्यवृद्धेः उपधावृद्धेश्च प्रवृत्तिः नास्ति, तत्रापि अपवादत्वात् इति वक्तव्यं भवेत्। ततः तस्मात् आदिवृद्धिस्थले अन्त्योपधावृद्धिः स्याताम् इत्यत आह।
तस्मात् आदिवृद्धिस्थले नाम अन्त्योपधावृद्ध्योः अपवादः आदिवृद्धिः इति वक्तुं न शक्यते। यतोहि सुश्रुतः अपत्यं सौश्रुतः इत्यत्र केवलम् आदिवृद्धेरेव प्रसक्तिरस्ति, न अन्त्यवृद्धेः प्रसक्तिः न उपधावृद्धेः प्रसक्तिः। अतः तद् अपवादत्वेन आदिवृद्धिः भवति इति वक्तुमेव न शक्यते। अतः तस्मात् आदिवृद्धिस्थले अन्त्योपधावृद्धिः स्याताम्। यत्र आदिवृद्धिः भवति तत्र अन्त्योपधावृद्धिः स्याताम् कुत्र इत्युक्ते औपगवः इत्यादिषु। नाम यत्र आदिवृद्धिः भवति तत्र अन्त्यवृद्धिरपि प्रवृत्ता वर्तते, उपधावृद्धिः प्रवृत्ता वर्तते। तादृशस्थले अन्त्योपधावृद्धिः भवेताम् इति शङ्कां मनसि निधाय इदानीं तत्र उत्तरं कथयति आदिवृद्धिः अन्त्योपधावृद्धिः बाधते इति। इति प्रश्नस्य आशयः। प्रश्नः अवगतः? अत्र कोऽपि प्रश्नः अस्ति? एतावत्पर्यन्तं पूर्वपक्षः, एतावत्पर्यन्तं जिज्ञासा। इदानीम् उत्तरं कथयति आदिवृद्धिः अन्त्यवृद्धिं बाधते, उपधावृद्धिं च बाधते इति। तावदवगतं वा? पूर्वपक्षः। श्रुतं खलु सर्वैः? आं महोदय। अस्तु। इदानीम् उत्तरं किम् इत्युक्ते आदिवृद्धिः नाम तद्धिते शुचामादेः इति सूत्रेण विधीयमाना आदिवृद्धिः अन्त्यवृद्धिम् इत्युक्ते अचोनिति इति सूत्रेण विधीयमानाम् अन्त्यवृद्धिम् एवमेव उपधावृद्धिम् इत्युक्ते अत उपधायाः इति सूत्रेण विधीयमानाम् उपधावृद्धिं च बाधते। आदिवृद्धिः बाधते नाम आदिवृद्धिरेव आगच्छति इति तात्पर्यम्। एतावत्पर्यन्तं तत्र मूलस्य आशयः। अतः उपगोः अपत्यम् इत्यत्र उपगु अ इत्यवस्थायाम् आदिवृद्धिरेव भवति न तु अन्त्यवृद्धिः इति कारणेन औपगु अ इदानीं गुणे अवादेशे औपगव अ इदानीं पुनः आदिवृद्धिः उपधावृद्धिः प्राप्ता चेदपि उपधावृद्धिं बाधित्वापि आदिवृद्धिरेव भवति इति कारणेन पुनः उपधावृद्धेः प्रसक्तिः नास्ति। अतः गुणे अवादेशे औपगव इत्येव रूपं भवति इति साधितम्। इदानीं पुष्करसदः नाम आदिवृद्धिः अन्त्यवृद्धिम् उपधावृद्धिं च बाधते इति वक्तुं किं प्रमाणम्? पाणिनिना कुत्रापि उक्तमस्ति वा, ज्ञापितमस्ति वा, बोधितमस्ति वा इति प्रश्ने समाधानम् उच्यते। पुष्करसदः अपत्यम् इत्यर्थे बाह्वादिभ्यश्च इति सूत्रेण इन् प्रत्ययः। बाह्वादिगणे पुष्करसद् इति शब्दस्य पाठः अपि कृतः। तर्हि पुष्करसदः अपत्यम् चयोद्वितीया शरिपौष्करसादेरिति वाच्यम् इति पुष्करसदः अपत्यं पौष्करसादिः इति तत्र वार्तिके प्रयोगो वर्तते। यतः पुष्करसदः अपत्यम् इत्यर्थे पुष्करसद् नस् इन् पुष्करसद् इ एवं पुष्करसद् इ इदानीं तत्र आदिवृद्धिः प्राप्ता तद्धिते शुचामादेः सूत्रेण
आदिवृद्धिः प्राप्ता, परन्तु अनुशतिकादीनाञ्च इति एकं सूत्रमस्ति। अनुशतिकादीनाञ्च, अनुशतिकादिगणे ये शब्दाः सन्ति तेषाम् उभयपदवृद्धिर्भवति, नाम उभयोः पदयोः आदिवृद्धिर्भवति। अतः किं जातं, पौष्करसद् इति आसीत्, पुष्करसद् इति आसीत्, इदानीं पौष्करसाद् इति भवति। पौष्करसाद्, यतोहि तत्र उभयोः पदयोः वृद्धिः पुष्करसद् इति शब्दे अनुशतिकादौ पाठात् तत्र उभयपदवृद्धिर्भवति। अतः पू इति उकारस्य तत्र पुष्करस् पुष्करसद् इत्यत्र अकारस्य अनयोः वृद्धौ पौष्करसाद् इति अग्रे इ इति वर्तते, इन् पौष्करसादि इति शब्दः निष्पद्यते। अत्र पुष्करसद् शब्दस्य अनुशतिकादौ पाठात् उभयपदवृद्धिः इति समाधानम्। तत्र इदानीं पौष्करसादिः इति शब्दसाधनीयः खलु। पुष्करसद् इति वर्तते, आदिवृद्धिं कुर्मः, पौष्करसद् इति भवति। रसद् खलु, उपधावृद्धिं कुर्मः, अत उपधाया सूत्रेण रसाद् इ भवति, नाम पौष्करसाद् इ। पौष्करसाद् इति सिद्धमेव खलु। तर्हि अनुशतिकादीनाञ्च इति सूत्रे अनुशतिकादिगणे पुष्करस्य शब्दस्य पाठः व्यर्थः खलु। पौष्करसादिः इति प्रकारान्तरेणापि साधयितुं शक्यते। आदिवृद्धौ उपधावृद्धौ च पौष्करसादि इति शब्दः साध्यते। तर्हि अनुशतिकादीनाञ्च इति गणे यः पौष्करसद् इति शब्दः पठितः उभयोः वृद्धिनिमित्तं स पाठः व्यर्थः स्यात्। व्यर्थं सत् एवं ज्ञापयति, आदिवृद्धिः उपधावृद्धिं बाधते, आदिवृद्धिः अन्त्यवृद्धिं बाधते, एवं रूपेण बोधयति। आदिवृद्धिः उपधावृद्धिं बाधते, अतः केवलं पुष्करसद् इत्यवस्थायां केवलम् आदिवृद्धिरेव भवति चेत् पौष्करसदिः इति स्यात्। अतः तत्र उभयपदवृद्धिनिमित्तम् अनुशतिकादीनाञ्च इति गणे पुष्करसद् इति शब्दस्य पाठः सार्थको भवति इति साधितम्। नाम अनुशतिकादीनाञ्च इति सूत्रे पुष्करशब्दपाठः एव आदिवृद्धिः अन्त्योपधावृद्धिः बाधते इति नियमं ज्ञापयति, बोधयति इति तात्पर्यम्। तदेव उच्यते, तत्र यदि आदिवृद्धिः अन्त्योपधावृद्धिः न बाधेत, नाम आदिवृद्धिः नाम तद्धितेषु चामादेः इति आदिवृद्धिः अन्त्यवृद्धिं वा उपधावृद्धिं वा यदि न बाधेत, तर्हि तदा आदिवृद्ध्या नाम पुष्करसद् इ इत्यत्र आदिवृद्ध्या उपधावृद्ध्या च पौष्करसादेः सिद्धत्वात् पौष्करसादि इति शब्दः सिद्ध्यति। तर्हि अनुशतिकादौ पुष्करसच्छब्दपाठः अनर्थकः स्यात्, सः पाठः अनर्थकः भवेत्। अतः किमुक्तम्, आदिवृद्धिः अन्त्योपधावृद्धिः बाधते इति उक्तम्। तं विषयम् अनुशतिकादीनाञ्च इति सूत्रे पुष्करशब्दपाठः बोधयति, ज्ञापयति इति। अस्तु, तर्हि इदानीम् आदिवृद्धिः क्रियताम्।
पुष्करशब्दपाठस्तु अस्तु उपगु इत्यवस्थायाम् आदिवृद्धिः क्रियताम् औपगु इति जातम् इदानीं तत्र अन्त्यवृद्धेः प्रसक्तिः अस्ति वा न वा अस्तु इदानीम् आदिवृद्धिः करणीया वा अन्त्यवृद्धिः करणीया वा इति सन्देहे आदिवृद्धिः कृता एकवारमेव द्वयमपि कर्तुं न शक्यते इति हेतोः आदिवृद्धिः अन्त्यवृद्धिं बाधते अथवा उपधावृद्धिं बाधते इति कृत्वा आदिवृद्धिरेव क्रियते आदिवृद्ध्यनन्तरं यदि अन्त्यवृद्धेः उपधावृद्धेः वा सम्भवः अस्ति चेत् यतोहि औपगु इत्यवस्थायामपि अचोनिति इति सूत्रस्य प्रवृत्तिः कर्तुं शक्यते खलु यतोहि अजन्ताङ्गमस्ति अग्रे णित् प्रत्ययः अस्ति अतः अवश्यं अचोनिति इति सूत्रेण अन्त्यवृद्धिरपि भवितुं शक्यते खलु इति चेत् अतः तक्र कौण्डिन्यन्यायात् सत्यपि संभवे बाधनं भवति इति विज्ञायते इति भाष्ये स्पष्टम् तक्र कौण्डिन्यन्यायात् सत्यपि संभवे बाधनं भवति इति तत्र विज्ञायते अस्य आशयः कः इत्युक्ते सर्वेभ्यः ब्राह्मणेभ्यः दधि दीयताम् इति सामान्यरूपेण उक्तम् तक्रं कौण्डिन्याय इति विशिष्य उच्यते कौण्डिन्यः इति यः ब्राह्मणः अस्ति तस्मै तक्रं दीयताम् इति सर्वेभ्यः ब्राह्मणेभ्यः दधि दीयताम् इति सामान्यरूपेण उक्तम् परन्तु तेषु ब्राह्मणेषु यः कौण्डिन्यः वर्तते तस्मै तक्रं दीयताम् इति विशिष्य उक्तम् अस्तु तक्रं दत्तं खलु तर्हि तक्रानन्तरं दधि दातुं शक्यते तक्रं पीतवान् तक्रं दत्तं तर्हि दधि अपि दातुं शक्यते खलु इति चेत् सत्यपि संभवे नाम तक्रदानानन्तरं दधिदाने संभवे अपि दधिदानं नैव क्रियते इति तस्य आशयः तक्र कौण्डिन्यन्यायस्य सः आशयः सत्यपि संभवे बाधनं भवति नाम तक्रदानानन्तरं दधिदानस्य संभवे दधिदानस्य संभवेपि पुनः दधिदानं नैव क्रियते सर्वेभ्यः नाम कौण्डिन्यं परित्यज्य अन्येभ्यः दधिदानम् इत्यर्थः तर्हि कौण्डिन्यस्य कृते तक्रदानम् इति तात्पर्यम् तद्वत् एकवारम् आदिवृद्धिः अन्त्यवृद्धिम् उपधावृद्धिं च बाधते चेत् पुनः संभवः अस्ति चेदपि आदिवृद्धेर्वा उपधावृद्धेर्वा संभवः अस्ति चेदपि पुनः नैव भवति तक्रकौण्डिन्यन्यायेन अत्र एकवारं यदि आदिवृद्धिः अन्त्यवृद्धिम् उपधावृद्धिं च बाधते तर्हि पुनः आदिवृद्ध्यनन्तरं संभवः अस्ति चेदपि तत्र अन्त्यवृद्धिरपि न भवति उपधावृद्धिरपि न भवति तात्पर्यम् अवगम्यते वा आं महोदय अवगतम् सर्वैः अवगतम् कोऽपि क्लेशः अस्ति न इदानीं तत्त्वबोधिन्याम् अवलोकयामः ननु उपगु इति स्थिते ओर्गुणात् परत्वात् अचोनिति वृद्ध्या भाव्यम् पूर्वमेव उक्तम् गुणस्तु पितृव्यादौ सावकाशः वायुवृत् पितृशसो यत् इत्यादिषु तत्र सावकाशः गुणः तत्र भवति यत्र गुणः पितृव्यादिशब्दे भवति तत्र वृद्धिः न भवति कृते च गुणे अवादेशे च इदानीं गुणः अपि कृतः अवादेशः अपि कृतः इदानीम् अकारः लभ्यते खलु अवादेशे तर्हि अतोपधायाः इति वृद्ध्या भाव्यं खलु इति चेत् अत आह आदिवृद्धिरिति
परत्वात् इत्यर्थः। परत्वात् आदिवृद्धिः अन्त्यवृद्धिम् उपधावृद्धिं च बाधते इति भावः। अन्त्योपधावृद्ध्योः अवकाशः अन्यत्र अस्ति। नाम गौः गोसु प्रथमाविभक्तौ एकवचने गोसु गोतो णिति ओकारान्तः गोशब्दः निद्वद् भवति। ओकारान्तात् गोशब्दात् यः सुप्रत्ययः अस्ति सः निद्वद् भवति। अतः णिति परे अचोनिति सूत्रेण वृद्धौ गौसु ऋत्वे विसर्गे गौः इति भवति। अत्र आदिवृद्धेः प्रसक्तिः नास्ति। एवमेव उपधावृद्धिः पाचकः इत्यत्र पच धातोः णुल् प्रत्ययः। अत्र अत उपधायाः इति सूत्रेण उपधायाः अतः वृद्धिः भवति णिति प्रत्यये। अत्रापि आदिवृद्धेः अवसरः नास्ति। अतः अत्र अन्त्यवृद्धिः उपधावृद्धिश्च अत्र सावकाशः वर्तते। एवं आदिवृद्धेस्तु सुश्रुत सौश्रुतः केवलम् आदिवृद्धेः अत्रैव अवसरः। कुत्र सुश्रुतः अपत्यं सुश्रुत इति शब्दः अस्ति तकारान्तः। अत्र अत उपधायाः इति वृद्धिः न भवति। एवं अचोनिति इति वृद्धिरपि न प्राप्यते। केवलम् आदिवृद्धिरेव प्रवर्तते। अतः अत्र कोऽपि बाध्यबाधकभावः नास्त्येव, प्रवृत्तिः नास्त्येव। परन्तु त्वाष्ट्रः जागतः इत्यादौ तु उभयप्रसङ्गे परत्वात् आदिवृद्धिरेव भवति। त्वाष्ट्रः जागतः त्वष्टुः अपत्यम् अत्र अन्त्यवृद्धिः प्राप्यते आदिवृद्धिश्च। जागतः इत्यत्र जगतः इदम् इत्यर्थे अण्प्रत्यये जगत् अत्रापि आदिवृद्धिः प्राप्ता उपधावृद्धिश्च प्राप्ता। किं करणीयमिति अत्र उभयप्रसङ्गे इत्युक्ते आदिवृद्धिरपि प्राप्यते अन्त्यवृद्धिरपि प्राप्यते आदिवृद्धिरपि प्राप्यते उपधावृद्धिरपि प्राप्यते इति उभयवृद्धिप्रसङ्गे परत्वाद् आदिवृद्धिरेव भवति। परत्वाद् आदिवृद्धिरेव भवति इति वक्तव्यम्। तर्हि आदिवृद्ध्यनन्तरं पुनः उपधावृद्धेः वा अन्त्यवृद्धेः वा अवसरः अस्ति वा इति चेत् लक्ष्यानुरोधेन अत्र सकृद्गतिन्यायस्यैव आश्रयणात्। लक्ष्यानुरोधात् नाम उदाहरणानुरोधात् सूत्राणां किं कार्यमस्ति इत्युक्ते इष्टसिद्धिरेव कार्यम्। अनिष्टसिद्धिः इति सूत्राणां कार्यं नास्ति। अतः लक्ष्यं किमस्ति तत्साधनीयं चेत् तदाधारेण सूत्राणां प्रवृत्तिः क्रियते। अतः इदानीं तक्रकौण्डिन्यन्यायः यथा उक्तः तद्वत् अत्र एकवारम् आदिवृद्धिः जाता चेत् पुनः तत्र अन्त्यवृद्धेः वा उपधावृद्धेः वा यदि प्रसक्तिः अस्ति तथापि न भवति। तक्षानुरोधेन अत्र सकृद्गतिन्यायस्यैव आश्रयणात्। सकृद्गतौ यद्बाधितं तद्बाधितमेव इति परिभाषा अस्ति। सकृद्गतौ यद्बाधितं नाम एकवारं द्वयोः प्रवृत्तौ यत् एकवारं बाधितमस्ति नाम अत्र अन्त्यवृद्धिः प्राप्ता आदिवृद्धिरपि प्राप्ता। परत्वाद् आदिवृद्ध्या अन्त्यवृद्धिः वा उपधावृद्धिर्वा बाधिता। सा एकवारं यदि बाधिता तर्हि बाधिता एव भवति। पुनः प्रसक्तिरस्ति चेदपि न भवति इति तात्पर्यम्। कथम् इति चेत् अनुशतिकादिषु पुष्करशब्दस्य पाठः अत्र लिङ्गम्। अनुशतिकादिगणे पुष्करशब्दपाठः अपि अत्र कारणम्। कथमिति चेत् पूर्वमेव उक्तम्। अन्यथा आद्युपधावृद्धिभ्यां पौष्करसादेः सिद्धत्वात् आदिवृद्ध्या उपधावृद्ध्या च नाम यदि आदिवृद्ध्यनन्तरम् उपधावृद्धिः भवति अथवा अन्त्यवृद्धिः भवति चेत्
तर्हि अनुशतिकादिगणे पुष्करसच्छब्दस्य पाठः नैव करणीयः। यतोहि स्वभावतः आभ्यां सूत्राभ्याम् आदिवृद्ध्या अन्त्यवृद्ध्या च उपधावृद्ध्या च रूपं सिद्ध्यति। पौष्करसादिः इति रूपं तु सिद्ध्यति। अतः अनुशतिकादिगणे पुष्करशब्दपाठस्य आनर्थक्यं स्यात् इति चेत् अत्र कश्चन पूर्वपक्षः अस्ति। न अनुशतिकादीनां च इत्यत्र पुष्करशब्दपाठस्य अन्यत् प्रयोजनमस्ति। किं तत्? पुष्करसदाचरति इत्यर्थे ठकि नाम चरति इति सूत्रेण तेन चरति इत्यर्थे ठक् प्रत्यये पौष्करसादिक इति रूपं साधयितुं तत्र अनुशतिकादीनां च इति गणे पुष्करशब्दस्य पाठः करणीयः अस्ति। तत्र आदिवृद्धिः अन्त्योपधावृद्धिः बाधते इति ज्ञापयितुम् अथवा पौष्करसादि इति शब्दं साधयितुं वा अत्र अनुशतिकादीनां च इति गणे पुष्करशब्दस्य पाठः नास्ति। पौष्करसादिक इति रूपं साधयितुं तत्र अनुशतिकादीनां च इति गणे पुष्करशब्दस्य पाठः कृतः इति पूर्वपक्षः। तर्हि तत्र निति निति इत्येव निति निति एव उपधावृद्धे स्वीकारात् न तु किति। यतोहि अत्र तु आदिवृद्धिः अन्त्यवृद्धिः इति उभयमपि न प्राप्यते। यतोहि ठक् प्रत्यये तत्र नित् नास्ति, णित् अपि नास्ति। अतः उपधावृद्धिर्वा अन्त्यवृद्धिर्वा न प्राप्यते ठक् प्रत्यये। तत्र तु किति च इति सूत्रे आदिवृद्धिः केनापि भवतु, परन्तु आदिवृद्धिः प्रवर्तते। अत्र अन्त्यवृद्धिः उपधावृद्धिश्च न प्राप्यते। यतोहि ठक् इति कित् अस्ति। यदि नित् प्रत्ययः णित् प्रत्ययः वा स्यात् तदा तत्र उपधावृद्धिः आदिवृद्धिः इति उभयमपि प्रवर्तते इति वक्तुं शक्यते। अतः पूर्वपक्षी कथयति पौष्करसादिक इत्यादि रूपाणि साधयितुं तत्र अनुशतिकादीनां च इति गणे पुष्करशब्दस्य पाठः करणीयः अस्ति। अतः सः पौष्करसादिः इति एव साधयितुं नास्ति। अतः आदिवृद्ध्या वा उपधावृद्ध्या वा साधयितुं शक्यते। अतः अनुशतिकादीनां च सूत्रे पुष्करशब्दस्य पाठः अनर्थकः इति यदुक्तम् अनर्थक्यं नास्ति। सः पाठः अनर्थकः नास्ति। किमर्थम् इत्युक्ते तस्य प्रयोजनमस्ति। किं प्रयोजनं? पौष्करसादिक इति रूपं साधयितुम् अनुशतिकादीनां च इति गणे तस्य पाठः अवश्यं करणीयः। नो चेत् पौष्करसादिक इति न सिद्ध्येत्। पौष्करसत्क इति किमपि अनिष्टं स्यात् इति पूर्वपक्षिणः आशयः। परन्तु अनभिधानात् ठगत्र न भवति इत्यादि समाधानस्य कैयटे स्थितत्वात्। तत्र तस्यापत्यमिति सूत्रे भाष्ये कैयटेन किमुक्तम् इत्युक्ते पौष्करसादिक इत्यादि प्रयोगाः एव न सन्ति। अनभिधानात् अनुक्तत्वात् अत्र ठग् न भवति। यतोहि एतादृशप्रयोगाः तत्र न सन्त्येव, व्यवहारे न सन्त्येव इति। अतः पौष्करसादिक इति रूपं साधयितुम् अनुशतिकादीनां च इति गणे पुष्करशब्दपाठः करणीयः इति यदुक्तं तद् नावश्यकम्। यतोहि तादृश उदाहरणान्येव न सन्ति इति उक्तम्। एतेन भिन्नविषये बाध्यबाधकभावः न उपपद्यते इति शङ्का निरस्ता। नाम एतावत् चर्चया किं सिद्धम्? पूर्वमुक्तमासीत् खलु भिन्नदेशेन उभयमपि प्रवर्तते इति। तथा नास्ति। तत्र भिन्नदेशः अस्ति चेदपि बाध्यबाधकभावः अस्ति इति एतावत् चर्चया अवगतम्। नो चेत् तत्र उभयोः प्रसक्तिरेव न भवति। यतोहि अनुशतिकादीनां च इति उक्त्वा आदिवृद्धिः अन्त्योपधावृद्धिः बाधते इति उक्तं खलु।
तेन एकस्मिन्नेव लक्ष्ये उभयोः प्रवृत्तिः भिन्नभिन्नस्थानेषु दर्शिता एकवारमेव। तेन तत्र भिन्नविषये बाध्यबाधकभावः नास्ति, समानविषये समानलक्ष्ये बाध्यबाधकभावः इति वक्तुं न शक्यते। यतोहि उक्तज्ञापकेन नाम अनुशतिकादीनां च इति सूत्रे पुष्करसच्छब्दपाठेन सत्यपि संभवे बाधनं भवति इति न्यायस्य आश्रयणीयत्वात् सत्यपि संभवे बाधनं भवति नाम आदिवृद्धिः पूर्वं कृता चेदपि अनन्तरम् उपधावृद्धिर्वा अन्त्यवृद्धिर्वा प्रवर्तते खलु इति चेत् न प्रवर्तते। यतोहि तत्र सत्यपि संभवे बाधनं भवति। तक्करकौण्डिन्यन्यायेन एकवारं तत्र आदिवृद्ध्या उपधावृद्धिः बाधिता चेत् बाधिता एव भवति, पुनः सम्भवः अस्ति चेदपि प्रसक्तिः अस्ति चेदपि न प्रवर्तते इति उक्तत्वात् तत्र बाध्यबाधकभावः भिन्नप्रदेशेऽपि भवति, केवलं समाने लक्ष्ये एव बाध्यबाधकभावः इति नास्ति इति तात्पर्यम्। नन्वेवमपि जागतः इत्यादौ उपधावृद्धिः बाध्यताम्। एवमपि जागतः इत्यादौ उपधावृद्धिः बाध्यताम्। जगतः इदमित्यत्र उपधावृद्धिं बाधित्वा आदिवृद्धिः भवति इति उच्यताम्। यतोहि तत्र जागातः इति नेष्टं, जागतः इत्येव इष्टम्, अतः उपधावृद्धिरेव भवतु, उपधावृद्धिं बाधित्वा आदिवृद्धिरेव भवतु इति उच्यताम्। एवमेव औपगः इत्यत्र तु आदिवृद्धिप्रवृत्तिवेलायाम् उपधावृद्धेः अप्राप्त्या नाम उपगु अ इत्यवस्थायाम् आदिवृद्धिप्रवृत्तिवेलायाम् उपधावृद्धेः अप्राप्त्या अत्र तु अन्त्यवृद्धेः प्राप्तिरस्ति, आदिवृद्धेश्च प्राप्तिरस्ति, परन्तु उपधावृद्धेः प्राप्तिः नास्ति एव इदानीं। नाम उपगु अ इत्यवस्थायां तद्धिते शुजामादेः सूत्रेण आदिवृद्धिः प्रवृत्ता, एवमेव अचोजनिति सूत्रेण अन्त्यवृद्धिः प्रवृत्ता, परन्तु अतोपधायाः इति सूत्रेण उपधावृद्धिस्तु इदानीं न प्रवर्तते। अतः उपगु अ इत्यवस्थायाम् आदिवृद्धिप्रवृत्तिसमये तद्धिते शुजामादेः सूत्रेण आदिवृद्धिप्रवृत्तिसमये उपधावृद्धेः प्रसक्तिः नास्ति। अतः उपधावृद्धेः अप्राप्त्या कथं बाधः स्यात्? नाम आदिवृद्धिः उपधावृद्धिं बाधते इति कथं वक्तुं शक्यते? एकस्मिन् समये उभयोः प्राप्तिरेव नास्ति खलु। स्थानं तु भिन्नं भिन्नं भवतु नाम, यथा पूर्वमुक्तं भिन्नदेशेऽपि बाध्यबाधकः भवति इति उक्तं, तत्र स्थानं तु भिन्नं भिन्नं भवतु, परन्तु एकवारमेव द्वयोः प्रसक्तिरेव नास्ति खलु इति तस्य आशयः। तत्र आहुः अत्र एवं वदन्ति, जागतः इत्यादौ उपधावृद्धेः बाध्यत्वे निर्णीते नाम जगतः इदम् इति तत्र आदिवृद्ध्या उपधावृद्धेः बाध्यत्वे निर्णीते क्वचित् कालान्तरप्राप्तायाः अपि तस्याः कालान्तरे नाम इदानीम् एकवारं वृद्धिः बाधिता, अनन्तरकाले पुनः प्राप्तिः अस्ति खलु, तस्याः उपधावृद्धेः नाम यदा उपगु अ इत्यवस्थायाम् अस्तु इदानीं तु उपधावृद्धेः प्रसक्तिः नास्ति, अतः अत्र आदिवृद्धिः निर्णीता नाम अन्त्यवृद्धिं बाधित्वा आदिवृद्धिः भवति इति उक्तं, परन्तु कालान्तरे नाम यदा ओर्गुणः इति गुणं कृत्वा अवादेशं कुर्मः, कालान्तरे तु इदानीं तु अतोपधायाः इति प्रवृत्तिः अस्ति खलु, इदानीं तु शक्यते खलु, तदा वा तस्याः बाध्यत्वं वक्तव्यमेव, तदा वा अतो उपधावृद्धेः उपधावृद्धिं बाधित्वा आदिवृद्धिः एव भवति इति कालान्तरे वा वक्तव्यमेव खलु इति आशयेन इदानीमेव आदिवृद्धिः अन्त्योपधावृद्धिः बाधते इति उक्तम्। स्यादेतत् अवगतं वा अत्र? आं महोदय अवगतम्। स्यादेतत् एवमपि भवितुम् अर्हति। किं तत्? यत्र आदिवृद्धिः न जाता तत्र अन्त्योपधालक्षणा वृद्धिः, यत्र आदिवृद्धिः न कृता तत्र अन्त्योपधालक्षणा वृद्धिः नाम अन्त्योपधा लक्षणा नाम अन्त्यलक्षणा उपधालक्षणा च वृद्धिः कस्मान्न भवति?
यथा व्यसोः भावः, व्यसोः इत्युक्ते यस्य प्राणाः गताः तादृशस्य भावः, विगताः असवः यस्य, तादृश व्यसोः भावः वैयसवम्। अत्र आदिवृद्धिः न जाता, तत्र आदिवृद्धिः न जाता, यद्यपि व्यसु इति ओर्गुणः इति वा अथवा शोजनिति इति अन्त्यवृद्धेः प्रवृत्तिरस्ति, एवम् आदिवृद्धेरपि प्रसक्तिः अस्ति, परन्तु न जाता। यथा वैयाकरणः व्याकरणमधीते वेद वा वैयाकरण इत्यादिषु तत्र आदिवृद्धिः न कृता। अत्र इगन्ताच्च इति अण् प्रत्ययः कृतः, अण् प्रत्यये आदिवृद्धिः प्राप्ता परन्तु नैव क्रियते। तत्र नैवाभ्यां पदान्ताभ्यां पूर्वोक्ताभ्याम् ऐच् इति ऐजागमः क्रियते, येन वयसु अ गुणे वयसो अ अवादेशे वयसव अं वयसवम् एवं रूपेण भवति। एवमेव व्यापदि भवन् नाम विशिष्टायाम् आपदि, आपदि भवन् वैयापदम् इति अस्ति। अत्र तत्र भवः इति सूत्रेण अण्, तर्हि व्यापद् ङि भवार्थे अण्, व्यापद् अत्रापि आदिवृद्धिः उपधावृद्धिश्च, व्यसु इत्यत्र आदिवृद्धिः अन्त्यवृद्धिश्च प्राप्ता, परन्तु अत्र वृद्धिः न जाता। अत्र आदिवृद्धिः न जाता, अतः अन्त्यवृद्धिरपि न भवति उपधावृद्धिरपि न भवति। यत्र यस्मिन् उदाहरणे आदिवृद्धिः भवति तत्रैव अन्त्यवृद्धिः न भवति, तत्रैव उपधावृद्धिः न भवति इति तस्य आशयः। वैयसवम् वैयापदम् इत्यादिषु आदिवृद्धिः न जाता, अतः तत्र अन्त्यवृद्धिरपि नास्ति उपधावृद्धिरपि नास्ति इति तात्पर्यम्। तत्र कैयटः कथयति तत्रापि ऐचौ परत्वात् तद्बाधकौ इति सर्वेष्टसिद्धिरिति। नाम एवं कथञ्चित् समाधानम् उच्यते, परन्तु तत्र कैयटेन किमुक्तम् इत्युक्ते तत्रापि ऐचौ भवतः खलु परत्वात्, अस्तु आदिवृद्धिः नास्ति चेदपि ऐचागमौ तु अपरत्वात् भवतः एव खलु, अतः तत्र पुनः अन्त्यवृद्धिरपि नास्ति उपधावृद्धिरपि नास्ति, आदिवृद्धिरेव भवति, अथवा आदिवृद्धिः नास्ति चेत् ऐचागमौ वा भवतः, अतः आदिवृद्धिः अन्त्योपधावृद्धिः बाधते इति वाक्यं शुद्धमेव, तदपेक्षितमेव इति सर्वेष्टसिद्धिः। अतः एवं रूपेण चर्चा कृता। अन्ततो गत्वा तात्पर्यं किं, निर्णयः कः इत्युक्ते आदिवृद्धिः अन्त्यवृद्धिं बाधते वधावृद्धिं बाधते इति स्वीकरणमेव वरम् इति एतावता तात्पर्यमुक्तम्। ओके, एवं विचाराः अत्र सन्ति। आदिवृद्धिः अन्त्योपधावृद्धिः बाधते इति वाक्यस्य नियमस्य एतावत्पर्यन्तं विचारः। कोऽपि प्रश्नः अस्ति चेत् प्रष्टुमर्हन्ति। महोदय, तत्र तत्त्वबोधिन्यां उदाहरणमस्ति न, चरति इति किमस्ति, पौष्करसादिक चरति इति वा? सम्यक् न, पौष्करसादिक पुष्करसदा, पुष्करसत् इति शब्दः, पुष्करसदा चरति, तेन चरति, चरति इति सूत्रेण ठक् प्रत्ययः कृतः। ठक् प्रत्यये पुष्करसद् ठक्, ठस्येकः इति इकादेशे पुष्करसद् इक, आदिवृद्धौ पौष्करसद् इक इति भवति। अस्तु, अनुशतिकादीनां च इति कथनात् उभयपदवृद्धिः, अतः पौष्करसादिक इति कश्चित् प्रश्नं पृच्छति, परन्तु तादृशशब्दाः एव न सन्ति इति अनभिधानात् ठक् प्रत्ययो न भवति। सम्यक्। तथा च पुष्करसादो अपत्यं पौष्करसादि न इति न, पौष्करसादिः पुष्करसादि अनुशतिकादीनां च इति गणे पुष्करसशब्दः अस्ति, अतः तत्र उभयपदवृद्धिः। सम्यक् ज्ञातं, धन्यवादः। ओके, अन्येषां प्रश्नः?
अस्तु तर्हि श्वः मिलामः 7:00 यथाग्निर्दाहिका शक्ति रामकृष्णे स्थिता हि या सर्वविद्यास्वरूपां तां शारदां प्रणमाम्यहम्।